श्रीगणेशाय नमः श्रीगुरुभ्यो नमः हरि ओणविमोचन नरसिंहस्तोत्रम् ध्यानम् वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवितं नरसिंहामहं भजे अथ स्तोत्रम् देवता कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवम् श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्कम् भक्तानां वरदायकं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधारिणं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात्सर्वपापघ्नं कदृजविशनाशनं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्विदिग्भयनाशनम् श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदश्रीशं दैत्येश्वरविदारणम् श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहे पीडितानां भक्तानां भयप्रदम् श्री नरसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशम् ब्रह्मरुद्रादिवन्दितम् श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये इत्थं यः पठते नित्यम् ऋणमोचनसिद्धये अनृणो जायते शीघ्रम् धनं विपुलमाप्नुयात् सर्वसिद्धिप्रदं तस्मात् सर्वप्रयत्नेन तस्मात्सर्वप्रयत्नेन स्तोत्रमिदं सदा इति श्रीनृसिंहपुराणे ऋणमोचनश्रीनृसिंहस्तोत्रम्